द्वादशस्वनिभ्यः द्वादशगुणितं यन्त्रं विलिख्य तस्य मध्ये हृल्लेखः लेखनीयः। हृल्लेखया अङ्कितं द्वादशभिः द्वादशाक्षरेभ्यः वासुदेवमन्त्रं वेष्टयेत्। कथं? ॐ नमो भगवते अं ॐ आं नम इं ॐ इं भं उं गं ॐ वं ॐ ह्रीं ऐं द्रीं ऐं वां ॐ स्वं ॐ दें ॐ अं ॐ वां अं यस्। तो ओम नमो भगवते वासुदेवाय इति मंत्रम नकार इति अकारेण अकारपूर्वकम अकार आम नम अम ओम अम इति प्रथमाक्षर द्वादश स्वरेभ्यः एकैकं द्वादशाक्षरस्य एकैकं वर्णं वेष्टयेत्। यद्वा एकैकं तत्र शृङ्खला वर्तते, वेष्टनं नहि। जो अकारम अम ओम आम नम ओम आम इम मौम ईम भ भम एवं द्वादशाक्षर मंत्राणां पूर्वं द्वादशाक्षर स्वराः षण्ढवर्ज्या स्वराः सानुस्वारा लेखनीय। तदनन्तरं द्वादशकोणेषु अष्टकोणे अष्टाक्षरम् बहिः तस्य हृल्लेखायाः परितः द्वादशस्वराः द्वादश वासुदेवमन्त्रस्य द्वादशाक्षराणि और षण्ढवर्ज्यमात्रकास्वरेभ्यः वेष्टितानि लिखेत। अस्य बहिः तेषु दलेषु यत् केसराः भवन्ति तेषां कोष्टकेषु खाते कर्णिकायां न कर्णिकायां नहि तस्य दलानाम् अन्तराले धराणाम् अन्तराले अष्टदलेषु वासुदेव नारायणाष्टाक्षरमन्त्रं लिखेत्। तदनन्तरम् अवशिष्टेषु चतुर्षु यदा ओम नकारः मकारः मोकारः नाकारः राकारः यकारः णाकारः यकारः तदनन्तरं शम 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 सम हम। तो एवं आहत्य द्वादशाक्षराणि भवन्ति। तदनन्तरं पुनः बहिरात् हृल्लेखया वेष्टनं कुर्यात् और ककारम् आरभ्य वकारपर्यन्तं लकारम् आरभ्य खकारपर्यन्तेभ्यः स्वरेभ्यः स्पर्श उष्माण और अंतस्थ और हलक्षेभ्यः तं यन्त्रं परिवेष्ट्य तदनन्तरं द्वादशगुणितयन्त्रस्य बहिः चन्द्रमण्डलम् अर्धचन्द्रम् लिखित्वा तस्य अभ्यन्तरे चतुरस्रं निर्माय और तस्य चतुर्षु कोणेषु री रि लिरि लिरि नपुंसकानां लेखनं कुर्यात्। चिद्रूपा चिन्मया चिंता मनुष्यी श्रोणि संज्ञका। तो येषु देवीनां तत्र चिद्रूपाया चिन्मया चिंतामणि इति वृश्चिक अस्य आवरणपूजायाम् एतासां पूजनं कुर्यात्। अर्थात् एतासां लेखनं विधाय ये चिद्रूपा इत्यादीनां द्वादशानां लेखनं विधाय आसामपि अर्चनां कुर्यात्। वृश्चिकयन्त्रस्य अर्चनया साधकः सन्तानं प्राप्नोति और धर्मेऽपि तस्य आस्था भवति। एवं मुक्तेन वृश्चिकराशियन्त्रेण सन्ततिः प्राप्यते और तस्य धर्मे आस्था भवति। इदानीं धनुर्यन्त्रं पठ्यताम्। षट्कोणाबद्धबाण विवरलसत् नारसिंहं तदन्तः षट्कोणाबद्धबाणविवरणतन्नारतुङ्गं तदन्ताः शक्तेर्बाह्ये परा नुपुररचितलघु सन्धर्णयुक्पञ्च पंचकाद्यं सुबाद्य। जी स्वामी चरणा। नवलोक्यते। जी स्वामी चरणम हम ध्वनि आया क्या? चलो वृश्चिक राशि व्याख्याता धनुः यंत्रे षट्कोणं विलिख्य तस्य बहिः आबद्ध बाणासनं दिवाकर महाभागानां पुरतः ग्रन्थः वर्तते। कथं दिवाकर शर्मा आगत जी स्वामी चरणा।
षट्कोणाबद्धबाण सनविबलसन्नारसिंहं तदन्ता शक्तेर्बाह्ये परानुपरचित पंचकाद्य पति बाणस्य आसनं धनुः बाणासनं बाणासनं मत्यत्र ये किं भवति बहुव्रीहिः वर्तते बाणासनं बाण एव आसनं मत्स्य इति बाणनै किन्तु बाणस्य आसनं धनुः तत्र एकं रेखां दत्वा तस्य उपरि यथा धनुराशिः लिख्यते यज्ञादौ तादृशं लिखित्वा तस्य परितः अष्टकोणं लिखेत् शक्तिर्बाह्ये परानु प्ररचित लघु संध्यरणयुक् पंचकाढ्यं बाणासनं तदनन्तरं षट्कोणं तदनन्तरं पंचकाढ्यं युगपञ्चकं पंचकद्वयाढ्यं किं पंचकद्वयं लघुसन्ध्यरण अ इ ओ रे लिरि इति एकं पंचकम् ए ऐ ओ औ अंग इति द्वितीयं पंचकम् इत्येतत् सन्धिपञ्चकम् वेष्टनक्रमं परानु प्ररचिता लिरि ऐं ह्रीं ऐं ऊं ॐ ईं औं अम् इति क्रमेण तस्य परितः तस्य षट्कोणस्य परितः वेष्टनं कुर्यात् अस्त्रीषु इति षट्कोणेषु इति अर्थः आमीं ऊं रीं लिरीं अह इत्येते शिष्टाः स्वराः उपरि लसतशूल प्राप्तवर्गम् तो षट्कोणस्य अग्रभागः षट्कोणं विलिख्य षट्कोणानाम् अग्रभागे शूलसदृशं निर्मीयते यथा ये यन्त्राणि भवन्ति तत्र शूलं निर्मीयते षट्कोणं विलिख्य तस्य षट्कोणानाम् अग्रे एकैकस्य कोणस्य अग्रे त्रिशूलसदृशं निर्मीयते तद्भवति शूलं निरमाय प्राप्तवर्गः त्रिकोत्यद् उजहुलवकं चापयत्रं यदेतत् अस्य अग्रे उजल यदुजहुलवक अष्टकोणेषु यदुजहुलवक अस्य नाम भवति कामबीजं विलिख्य तदनन्तरं होम बीजं लिख्य अस्य धनुः यन्त्रस्य हर्षा सुनन्दा दारुणा गगना घोरा रमा द्राविणी वीरा वीरिणी हारिणी सारिणी मन्दारिका द्वादश शक्तयः भवन्ति एतासामपि पूजनं कुर्यात् तो अस्य धनुर्यन्त्रस्य पूजनस्य किं फलं लक्ष्मी सन्ततिः बुद्धिवश्यं बुद्धिः वश्यं पटुता कान्तिः और शुभा भक्तिः अस्य धनुर्यन्त्रस्य पूजनेन भवति हाजी बॉबी जी मकर यंत्रम पठ्यते मध्यस्थाया परितो विलसदनुपरात् परप्राक्परार्धं सिंहारणान्तस्सुगण्डः ग्रहणार्णवृतं च तद्बाह्ये षोडशार्णाक्षरवृतमुव उद्योतितं कोणराज सोऽहं हंसाक्षराद्यं मकर भवविदं यन्त्रमिष्टार्थदायी बॉबी भट्ट जी बर्तदे जी स्वामी जी मम ध्वनि न आयाति निर्गत मध्यस्थाया परितौ आगत पुनः पठ्यत जी स्वामी जी मम ध्वनि आयाति मध्यस्थाया परितौ तो ध्वनि न आयाति आया परितो विलसदनुपराप्ति स्वरप्राप्तरार्थं सिंहारणान्तस्त्रिगण्डपुरितहरिहरार्णं ग्रहाणावृतं च तद्बाह्ये षोडशार्णक्षरवृतमुभकोद्योतीतं पुनः कोणराजत्सोऽहं हंसाक्षराढ्यं मकरभवमिदं यन्त्रमित्रार्थदायी कस्य आसीत् मकर यंत्र जी मध्यस्थाया परितौ अनुपराक्त स्वर आप्त स्वर प्राग परार्धम इति अर्थात पूर्वम
अम्मः आम् ईम् ईम् एवं एकम प्रथमम अन्त्यम द्वितीयम तृतीयम एवं औम् इति क्रमेण प्रथमः स्वरः अन्तिमः स्वरः द्वितीयः स्वरः चतुर्दशमः स्वरः एवं क्रमेण सिंहारणान्ताः एवं सम्पूर्णं वेष्टयेत् किं मध्यस्थां अ, मध्यस्थायाः मध्यस्थ अच्छा मध्ये भवति क्षरोङ्कारः क्षरोङ्कार विशिष्ट कोणत्रयम् कोणत्रयस्य बहिः अकारम् आरभ्य और एवं क्रमेण अनुपरात्त स्वर प्राक् परार्धम् इति प्रथमः अन्तप्रथमः षोडशः द्वितीयः पञ्चदशमः तृतीयः चतुर्दशः एवं कृत्वा परितः वेष्टनं कुर्यात् गृहारणावृत्तिः हरिहरवाक्ये तो आदौ हरिहर इति हरिहर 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 इति लिखित्वा तस्य बाह्ये ग्रहाणां ग्रह गृहाणाम् अक्षराणाम् वर्णानाम् अर्थात् ग्रहाणाम् अक्षराणां वर्णान् लिखेत् ग्रहाणा भवन्ति अकारस्वराः भवन्ति सूर्यस्य यरलवाः भवन्ति चन्द्रमसः ककारः भवति कवर्गः भवति कुजस्य क चवर्गः भवति बुधस्य बुधः टवर्गः भवति गुरुः पवर्गः भवति शुक्रः टवर्गः भवति शुक्रः पवर्गः भवति शनैश्चरः और शासा भवति राहु ह लाक्षा भवति केतुः तो तस्य परितः एतान् स्वरवर्णान् ग्रहारणावृत्तिः हरिहरबाहो षोडशारणावृत्तिश्च तथैव कुर्यात् षोडशारणा स्वदर्शने वक्ष्यमाणो ग्राह्यः अत्र षोडशारणः इति ओं नमो भगवते महासुदर्शनाय हुं फट् स्वाहा अस्यैव षोडशाक्षरी नाम भवति अत्र षोडशाक्षराणाक्षराभ्यां व्रतम् इति शक्तिवेष्टनात् बाह्यमातृकावृत्तिरपि उक्ता स्वक्षेत्रवर्तिन इत्युक्तं द्व्यावरणं सर्वत्र समानम् इति केचित् सर्वथापि तत्र पृथक् गणनार्हम् यद्यपि ग्रहावरणं यथावत् वर्तते समानं वर्तते तथापि एतेषां पृथक् ग्रहणं गणना क्रियते केशवादि आवरण एव अन्तर्भूतत्वात् इति अवगन्तव्यम् तो पृथग्गणनायाः सति अपि केशवादि केशवादि नामसु एव एतेषाम् अन्तर्भावः भवति इति अस्य मकरराशियन्त्रम् आवरणम् अस्य यन्त्रस्य शक्तयः का खलु मेधा हर्षा श्रद्धा कृपा रतिः वाक् सरस्वती प्रीतिः वाणी तृतीयावृत्तिरुक्ता मकरे विधानेऽस्मिन् तृतीयावृत्तिः वाणी इति च केशवादिभिः सहिता ग्राः क्रमात् स्वक्षेत्रवर्तिनः स्युः एतद्विधानम् अर्चयित्रीणाम् अनेन मकरराशियन्त्रस्य विधानेन धनधान्यादिसमृद्धिर्भवति इदानीं कुम्भराशियन्त्रं पठ्यताम् शक्तिश्रीकामबीजै श्री काम बीजै फुटित हरिहर ब्रह्मभिश्चावृत्तान्तर्बीजं कोणभिषटगत्पुरत् नृहरि बीज प्रतिद्योतितञ्च आदिक्षान्तैश्च वर्णैर्व्रतमवनि गृहाद्बन्ध कोणान्तकामा श्रीशक्तिच्छमार्ण चिन्ता मणिमनुतदिदं श्रीकरं कुम्भयन्त्रम् कुम्भयन्त्रे सर्वादौ श्री शक्ति श्री तदनन्तरं ह्रीं हरिः श्रीं हरः और क्लीं ब्रह्म एवं क्रमेण आवृत्ति आदिक्षान्तैः हरि तत्र शक्तिबाह्ये अवनिग्रह शक्ति श्रीकामबीजै पुटित हरिहर ब्रह्म ब्रह्मभिः आवृत्तान्तबीजं कोणद्विषटक द्विषटक द्वादश स्फुरित नृशरिबीज प्रतिद्योतितं नृशरिबीजं श्रोमबीजं प्रतिद्योतितम् आदिक्षान्तवर्णैः वृत्तम् अवनिग्रह चतुष्कोणं गृहद्वन्द्वकोणान्तकाम श्रीशक्ति क्षमारण चिंता शक्ति श्रीबीजं शक्तिबीजं क्षमा धरणीबीजं चिंतामणिबीजं च तत्श्रीकरं कुम्भयन्त्रम् अर्थात कुंभराशेः मूलाधारे द्वादशगुणितयन्त्रं वर्तते प्रथम द्वादशगुणिते यन्त्रे द्वादशगुणितयन्त्रं निर्माय तस्य कर्णिकायां शक्तिबीजं ह्रीं लिखे
तदनन्तरं श्रीं ह्रीं श्रीं क्लीं, तदनन्तरं हरिहर और ब्रह्मा, ह्रीं हरि श्रीं हर क्लीं ब्रह्मा इति क्रमेण येन श्रीं श्रीं ह्रीं हरि श्रीं हर क्लीं ब्रह्मा ह्रीं हरि श्रीं हर क्लीं ब्रह्मा इति क्रमेण परितः वेष्टनं कुर्यात्। कतिवारं लिख्यते? चतुर्वारं चतुर्वारं लिखिते चतुर्वारं लेखनेन तत् आहत्य द्वादशकोणाः भवन्ति। तदनन्तरं द्वादशकोणेषु क्षरौं बीजं लिखित्वा अकारादिक्षकारेभ्यः सम्पूर्णं यन्त्रं वेष्टयेत्। तत्पश्चात् यन्त्रं यन्त्रात् बहिः चतुरस्रयुगमं निर्माय अष्टकोणेषु प्रागादिदिक्षु कामः श्रीरति शक्ति धरा दिक्षु उपदिक्षु चिन्तामणि बीजम् अहिर्लेखां लिखेत्। एवं भवति कुम्भयन्त्रं। कुम्भयन्त्रेण किं भवति? लक्ष्मी प्राप्तिः भवति। अग्रे पठ्यताम्। अच्युतकामिनी भानुमनुज्ञा विश्वतनुर्विमला हरिभद्रे विमला हरिभद्रे सूक्ष्म सरस्वती नंदन संध्या स्यादिति मध्य कथा वृद्धिरेशा अवनि पशुपुत्र संपदमपि पितृसौख्यं च हरप्रबोधं च कुरुते विधानमेतत् प्रयुक्ते च निर्वृत्तं परमाम्। परमाम्। अच्युतकामिनी भानुमनुज्ञा। अच्युतः कामिनी, भानुः मनोज्ञा, विश्वतनुः विमला, हरिः भद्रा, सूक्ष्म सरस्वती, नंदन संध्या। एतेषां 1 2 3 4 5 6 षट्कोणेषु षड्युगमानां वर्जना क्रियते। प्रथमपादाचार्य विवरणकारमते विवरणे कुंभराशि पूजा विधाने अंग वासुदेवादि अच्युत अनंत केशव मत्स्य केतु इंद्र इत्यादीन आहस्य नवावरण पूजनं भवति। अनेन विधिना यदि कुंभ यंत्रस्य अर्चना क्रियते तो साधकः धन धरा पुष्प पशु इत्यादि संपदां प्राप्नोति, पितृसुखम् अपि प्राप्नोति और सर्वान्ते स्वान्तः चेतना अर्थात निर्वृत्तिं परमां निर्वृत्तिं मोक्षं च प्राप्नोति। अर्थात मकर यंत्रस्य कुंभ यंत्रस्य उपासकाः अर्चकाः भुक्तिं मुक्तिं च प्राप्नोति। व्यन्वेष्यद्रह्स्वदीर्घा समभिवृतमः बीजमस्रेषु षट्सु। पठ्यताम्। द्योतपौर्मारलक्ष्मी गिरुदु हृति धरा बीज कंप्रं स्मेतं बीतम काद्ये कशांत बहिरपि चको नाट्यकोल्लाल सिंह सर्वार्थान् साधकेभ्यो वितरति विधिवत् कल्पितं मीनयन्त्रम्। यदि विधिवत् मीनयन्त्रं कल्प्यते लिप्यते तर्हि साधकस्य सर्वान् साधकेभ्यः सर्वार्थान् धर्मार्थकाममोक्षान् विदधति। कथं लिखेत्? मीन राशि द्विस्वभावकः अत मीनयन्त्र षड्गुणितम्। षड्गुणिते मध्ये महाबीजं तस्य परितः ये महाबीजं मन्ये हरिलेखा इवत्र भवति। षड्द्यौत अन्य ह्रस्वदीर्घः समीकृत महाबीजं विन्यसे व्यन्येष्यद् ह्रस्व इति अमाम् ॐ ह्रीं ह्रीं लीं लीं ॐ ऐं ऐं ॐ अमः इति क्रमेण पूर्ववत् यथा लिखितं तथैव आवृत्तिः कार्या विधिवत् कल्पितं यन्त्रहलादि यन्त्रहृदादिकं सूचयति। हृदं तस्य यन्त्रे यत् गह्वरं कोण इत्यादिकं निर्मीयते यन्त्रलेखनसमये तद् एवं विधं यन्त्रं भवति। तत्र षड्गुणितयन्त्रस्य मध्ये महाबीजम् अस्य परितः स्वराः अस्य परितः यन्त्रस्य षड्कोणेषु सौः क्लीं श्रीं ह्रीं ग्लौं प्रौं इति षड्कोणेषु षड्बीजाक्षराणि लिखित। तदनन्तरं ककारम् आरभ्य वकारपर्यन्तान् वलयः
कं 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 घं घं चं चं जं झं झम् इति वलयं निर्माय द्विवारं तस्य कादि कादिशान्त वर्णानां लेखनं कुर्यात्। तदनन्तरम् अष्टकोणेषु हंसं हंसः इति लिखेत्। तदनन्तरं कोकोणाष्टकोल्लासी हंसः, कोणेषु हंसः और दिक्षु और कोणेषु हंसं लिखित्वा एवं विधं मीनयन्त्रं निर्माय अस्य अर्चनया साधकानाम् अभीष्टं फलति। हृष्टिरस्य मन्त्रस्य शक्तया का हृष्टिर्व्युष्टिस्तुष्टिरिष्टा सपुष्टिकान्तिर्वेदा मंगला वामसंज्ञा दुर्गा प्रज्ञा भारती मध्य संस्था वाक् सामर्थ्यम श्रीकरम स्यात् विधानम। तो भारती इत्यादि द्वादश दृष्टि व्युष्टि तुष्टि इत्यादि शक्तीनां पूजनं क्रियते। द्वादश शक्तीनां पूजनं क्रियते। द्वादश शक्तीनां पूजनेन वाक्पटुत्वम् अर्थात वाग्मी भवति। अस्य अर्चकः संपत्तिं प्राप्नोति और संपत्ति प्रदानं करोति। अयं यन्त्रः पूजितः। वासुदेव तत्र आवरण पूजायाः क्रमे वासुदेव ऋषिकेश केशव ध्वज इंद्र इत्यादीनां सप्तावरणम् येषां सर्व बहिरात् यथा पुरा प्रोक्तं भूपुरं द्विवलयान्वितं भवति। तृतीये केतु इत्यादि इंद्र अग्नि यम निरति वरुण वायु इत्यादीनां पूजनम्। अस्य अस्य ये पुण्यभाजाये विविधाने धरणीव्रतादि दीक्षा विधीन विधिना प्रकुर्युः। धरणीव्रतम धरणी ये पृथ्वी इत्यादि धरणीव्रतं कश्चित् व्रतं भवति पृथिव्याम् उपविश्य यद्वा धरणीव्रतं पयसक्तु स्थण्डिले शय भूमौ शयनादि व्रतं ये अनुपालयन्ति तेभ्यः ते पुण्यभाजो नितरां स्मृत्या सपुत्रदारा सुखिनो भवन्ति। मीनयन्त्रस्य एतत् फलं वर्तते। अन्यत् फलं दीर्घायुषो मुख्यतरेन्द्रियाश्च महाप्रभावास्तमसमानवीर्या कलेवरान्ते विगताधयस्ते विष्णोरनन्यं पदमाप। काले कालात्यये कलेवरान्ते कलेवरान्ते कलेवरस्य यदानीम् अन्तः मृत्योरनन्तरं ते विष्णोः परमं पदं प्राप्नुवन्ति इति द्वादश राशीनां यन्त्राणां तेषां शक्तीनां और तेषाम् अर्जुनेन किं फलं भवति इति एतावता मीमांसितम्। येभिर्विधेया कलशाश्च तत्तत् मासोक्तयन्त्रेषु नरैर्यदाव। राशिशक्तीनां पूजनावसरे यथात्र यन्त्राणां निरूपणं कृतं तथैव निर्माय तेषां मध्ये एकैकः कुम्भः कलशः स्थापनीयः। तस्मिन् दीक्षादिसमये तस्य मध्ये किमपि कलशेषु विनिक्षिपेद कलशेषु विनिक्षिपेद हाटकपट्टे सुवर्णपट्टे यन्त्रं निर्माय स्वर्णफलके द्वादश राशीनां यन्त्राणि निर्माय और द्वादश घटान् संस्थाप्य तेषु घटेषु तत्र मेघादीनां यन्त्रान् निर्माय तेषु निक्षिपेत। तदनन्तरं तेन यन्त्रकलशं गुरवे प्रददातु संयतमतिः सुमतिः। तदनन्तरं तेभ्यः गुरुणा तेभ्यः शिष्यः अभिषिच्यते। गुरोश्च तस्मिन् लिखितं यत् यन्त्रं सुवर्णमयं यन्त्रं भवति तद्गुरवे पीयते। सम्पूर्णं कुम्भ एव तत्र घट एव गुरवे दुरितापनोदविद द्युतैर्यशुश्रेयसम्पदि संयतये। अनेन किं भवति गुरोः यन्त्रकलशं च अभिषिच्य यन्त्र गुरुश्च यन्त्रकलशेभ्यः शिष्यम् अभिषिञ्चेत् और गुरुः शिष्यः तान् कलशान् तस्मिन् निक्षिप्तान् हाटकपट्टान् यस्मिन् यन्त्रादीनि लिखितानि सन्ति तान् सर्वान् गुरवे दद्यात्। अनेन दुरितानां पाप्मनाम् अपनोदनं भवति। दुरितापनोदविधये द्युतये यशस्ये। अनेन दुरिताः पाप्मा नश्यन्ति और द्युतिमान् भवति यशस्वी भवति श्री प्राप्यते मतिसंयते अर्थात लक्ष्मी मतिः तस्य
एकाग्रचित्तवृत्ताकः स शिष्यः भवति तस्य येषां यागविधीनाम् एकेन तु पूजयंस्तदवसाने तत्तन्मूर्तिप्रीति संस्तोतव्यो अनया हरिस्तुत्या। एवम् एकैकस्य एकैकस्य एकैकायाः राश्याः यन्त्रं निर्माय तेन भगवतः अर्चनां विधाय द्वादशयन्त्रेषु द्वादशघटेषु भगवतः अर्चनादिकं विधाय तदनन्तरं अनेन विष्णुस्तोत्रेण स्तवनं कुर्यात्। तो स्तोत्रं कीदृशं पठ्यतां। प्रसीद भगवन्मह्यं मज्ञानकुण्ठितात्मने तवाङ्घ्रिपङ्कजरजोरागिणीं भक्तिमुत्तमाम् अजप्रसीद भगवन्नमितदितिपञ्जरा अप्रमेय प्रसीदात्मदुःखान् भवति। हे भगवान्, हे श्रीहरिः, मह्यं ममोपरि अज्ञानात् कुण्ठितात्मने अज्ञानेन मम अहं स्वस्मिन् कर्तृत्व भोक्तृत्व सुखित्व दुःखित्व इत्यादीन् आरोप्य अतीव कुण्ठितोऽस्मि। तदम् अज्ञानेन प्रसीद भगवन्मह्यम् अज्ञानात् कुण्ठितात्मने तवाङ्घ्रि पज पङ्कजरजो रागिणीं भक्तिमुत्तमाम्। तो भक्तिमुत्तमाम् अग्रेण अन्वय अज प्रसीद उत्तमां देहि इति वाक्यशेषः। प्रसीद भगवन्मह्यं मह्यं अज्ञानात् कुण्ठितात्मने तवाङ्ग्रे पङ्कजरजोरागिणीम् उत्तमां भक्तिं प्रयच्छ इत्यस्य पदसङ्गतिः भविष्यति। अज प्रसीद भगवन्नमितद्युतिपञ्जर प्रमेय प्रसीदास्मद् दुःखहन् पुरुषोत्तम। हे दुःखानां व्याघातकः पुरुषोत्तमः, हे अजः जन्मादिरहितः, हे भगवन् भग अर्थात् षण्णां भग इति ऋणा भवति ऐश्वर्यस्य समग्रस्य वैराग्य यशस्श्रियः येषां निदान अमितद्युतिपञ्जरः। ये अमितद्युतिः यस्य परितः यदा सूर्यस्वप्रभा प्रवेकेण सूर्यः आच्छन्नः भवति तदैव भगवान् श्रीहरिः विष्णुः स्व अमितद्युति पञ्जराभ्यन्तरे निगूढः भवति। तो एवं विधः अप्रमेयः प्रमातृकूटौ यस्य कदानीमपि प्रमेयकूटौ यस्य अवतारः न भवति, हे तादृश भगवन्, हे दुःखस्य हर्ता पुरुषोत्तम प्रसीद। अस्मद्दुःखम् अस्मदादीनां दुःखादीनां हर्ता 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 पुरुषोत्तम अस्माकम् उपरि तत्र प्रसन्नो भव प्रसीद। स्वसंवेद्यरूपत्वात् रूपात्मनानन्दात्मन्ननामय अचिन्त्यसार विश्वात्मन् प्रसीदेश निरञ्जन। स्वसंवेद्य रूप स्वसंवेद्यः यस्य प्रकाशनाय अन्यत् कश्चित् प्रकाशान्तरम् नापेक्षते तदप्रमाणभूत प्रमाणस्य विप्रमाणभूतः तस्य सिद्ध्यर्थं कश्चित् प्रमाणादि आडम्बरः न अपेक्षते। यत्र लक्ष्यः अलक्ष्यत्वात् लक्षणप्रमाणाभ्यां भवति वस्तुसिद्धिः तत्र प्रमाणस्य विप्रमाणभूतत्वात् तस्य वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत भेदविदेव चाहं निधिरीत्या स्वसंवेद्य। तर्हि स्वसंवेद्यत्व स्वस्मिन्नेव स्वात्मानं जानाति स भवति स्वसंवेद्यः। ये तादृश आत्मन् आनन्दात्मन् अनामय अनामय संसार रोगादि रहितः हे आनन्दात्मन् निर्दशय आनन्दरूप अचिन्त्यसार यस्य सारः अचिन्त्य चित्त अर्थात चिंता चिंतन चित्तादि अंतःकरण असंभिन्नत्वात् अचिन्त्य। हे विश्वात्मन् प्रसीद। हे निरंजन अंजनम अंजन भवति ये आच्छादकम् आवारकत्वं तद्रहितं तन्न विद्यते यस्य इति निरंजन। हे निरंजन हे ईश प्रसीद। प्रसीद तुंगतुंगानां प्रसीद शिवशोभन प्रसीद स्पष्ट गंभीर गंभीराणां महादिते। हे तुंगतुंगानां तुंगतुंगानां शिखराणां शिवः
तुङ्गतुङ्गानां ये तुङ्गानां पर्वतानां पर्वतशिखराणां प्रसीद तुङ्गतुङ्गानां उच्चानाम् उच्चेषु पर्वतसौधशिखरेभ्यः अपि उच्चतरः हे शिव हे शोभना प्रसीद स्पष्ट गंभीर गंभीराणाम महातिथि हे स्पष्ट अच्छा स्पष्टे अच्छा गिरीश अच्छा वदामसि इत्यादि तत्र प्रोक्तं गीत रुद्र्यां हे गंभीराणां महातिथे हे गंभीरः स्पष्टः प्रसन्नः स्पष्टः गंभीरः और गंभीरेषु अपि यः महाद्युतिमान् यः हे शिव ममोपरि प्रसीद प्रसीदार्द्रार्द्रजातीनाम् आर्द्राणाम् आर्द्रजातीनाम् उपरि प्रसीद प्रसीद अन्तान्तयायिनाम् ये अन्ते अंतम अर्थात ये आर्द्रार्द्र जातीनाम ये आर्द्र आर्द्र जातीनाम आर्द्रम आर्द्र आर्द्र जातीनाम अंतयायिनाम अंतः आर्द्र जातीनाम अंतयायिनाम अंतकस्य भी अंतकः और आर्द्राणाम अपि आर्द्रः तत् करुणया आर्द्र आर्द्र इति कारुण्य विपेक्षया भवति आर्द्र आर्द्राणां परमकारुणिकानाम् अपि परमकारुणिकाः ये और जाति अन्तान्तयायिनाम् अन्तयायिनः ये केचन मर्त्यधर्माणः तेषामपि अन्तकाः ममोपरि प्रसन्नः भव गुरोर्गरीय सर्वेषां प्रसीदानन्तदेहिनां पठ्यतां पंडित जी। जी जी स्वामी जी। गुरोर्गरीय सर्वेशा प्रसीदानंत देहिनां जय माधव मायात्मन जय शाश्वत संकवित जय सुंदर सौम्यात्मन जय केशव केशियन जय शारंग धर श्रीवन जय नंदक नंदना जय चक्र गदा पाणे जया जय जनार्दना जय रत्नो कराबद्धा करीताकांत मस्तका जय पक्षपति छाया निरुद्धार कराकरा नमस्ते दरकारापे नमस्ते वधुसूदन। हनुमति गरुड़ः पक्षपति गरुड़ः जी जय पक्षपति छाया पक्षपति छाया और अनिरुद्धार जो अनिरुद्ध अर्क कराकर आकरः अनिरुद्ध अर्कः ये सूर्य सदृशः यस्य करे भवति किं नाम चक्रम नमस्ते नरकाराते नरकासुरस्य आरातिः नरकाराते नमस्ते मधुसूदन नमस्ते नलिनापांग पांग नमस्ते नयनांजना न आपहरेशाना नमः सर्वभयापः नमः संकृत सर्वात्मन नमः संभृत कौतुभ नमस्ते नयनातीता नमो अतिक्रांत वाक्पत नमो विभिन्न गेयाशा नमः स्मृतिपथातिक नमः त्रिमूर्ति भेदेन सर्ग स्थित्यंत हेतवे विष्णवे त्रिदशाराति जिष्णवे परमात्मने चक्रभिन्नारि चक्राय चक्रणे चक्रबंधवे विश्वाय विश्ववंदाय विश्वभूतात्मने नमः नमो नमोस्तु योगी ध्येयाय नमोस्त्वध्यात्मरूपिणे भक्तिप्रदाय भक्तानां नमस्ते मुक्तिदायिने मनोवाक् भक्तानां भुक्तिप्रदाय भक्तानां नमस्ते मुक्तिदायिने भक्तानां कृते भुक्तिं भोगम् अपि प्रयच्छति स्वर्गवैकुण्ठादिलोकेषु और मुक्तिदायिने सद्यः मुक्ति स्वात्मा भेदेन अभ्युपगमकत्वात् मोक्षम् अपि प्रयच्छति मनोवाक्काय ज्येष्ठा स्युः ध्यानस्तुति नमस्क्रिया देवे हे कर्म भक्तिदायिने हे भक्तिदायिने हे मुक्तिदायिने मम मनसा वचोभिः शरीरेण यत्किमपि मया चेष्ट्यते तत्सर्वं भवतां ध्यानस्तुति नमस्क्रिया स्यात् अर्थात मया यं यं यद्यत् क्रियते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा नुसृतस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि तत्र स्वस्मिन् यत्किमपि मनोवाक् चेष्टापि यत्किमपि क्रियते तत्सर्वं भगवदाराधनं भवति दिवेश कर्म सर्वं मे भवेदाराधनं तव विषयेष्वपि संगो मे हुतं विष्णु तवाच्युत
विषयेष्वपि संगो मे हुतं विष्णो तव विषयेषु यद् विषयेन्द्रियसन्निकर्षजन्य यत्किमपि प्रतीतिः भवति तदपि तद्विषयान् भुञ्जानः अपि मया भगवतः होमैव तावत् स्यात्। इंद्रियार्थेतु अंतरनिरिंदन समिंदन मेधमाने मोहांधकार परिपंथिनि संविदाग्नौ कस्मिंश्चित् अद्भुत मरीचि विकास भूमौ विश्वं जुहोमि वसुधारि शिवावसामि। कृष्णा वर्तमना नित्यम अक्षवृत्तिं जुहोम्यहम्। तो यत्किं विषयेषु जन्मो संगः भवति तच्च भवतां होमतुल्यं स्यात्। इति हवन जपार्चा भेदतो विष्णुपूजा निरत हृदय करमा यस्तु मंत्री चिराय सकल सकल कामान् प्राप्य हृष्टान्तरात्मा जनन मृत्यु वियुक्ता उत्तम मुक्तिमेति। हवन जप अर्चना इत्यादीनां एतावता ये केचन भेदाः भिन्न भिन्न प्रकाराः अत्र प्रतिपादिता भगवता अस्मिन् ग्रन्थे। विष्णु पूजा निरत हृदय कर्म विष्णोः पूजायां यः सदैव निरतः चित्तेन हृदयेन यः तत् विष्णोर्पूजासु निरतः समन्त्री चिराय सकल कामान् प्राप्य तेन तस्य सर्वापि कामना पूर्यन्ते। मनसि प्रसादः भवति हृष्टान्तरात्मा जनन मृत्यु वियुक्ता तस्य जन्म मृत्यु परंपरायाः विच्छेदः भवति और उत्तमा मुक्तिम् अर्थात् सर्वोत्तमा मुक्तिर्भवति सद्यः मुक्ति तां परंपरया विवेक वैराग्य परिपाक पुरस्सरं महावाक्यार्थम् अवाप्य ब्रह्मात्मैक्य ज्ञानं प्राप्य स तु मोक्षम् अपि प्राप्नोति। अथोच्यते द्वादश वर्ण संज्ञो मंत्र सुसांगः सजपः सोम विधानतोऽयं प्रतिजप्य भक्त्या मुक्तेश मुक्तेश पदं भवेत्। इदानीं द्वादशाक्षर मंत्रस्य द्वाविंशे पटले अस्य निरूपणं भवति। द्वादशाक्षर मंत्रस्य अस्मिन् नित्याषोडशी कारणवे भगवती पृच्छति परमेश्वरं भगवतः सर्वेपि यन्त्राः तन्त्राः सर्वविधाः पञ्चस्रोताः किम् एकादश वा दश वा पञ्चस्रोताः यत्किमपि तन्त्रं वर्तते तत्सर्वं भवता अस्माकं कृते मम कृते तत् ज्ञातं किन्तु नित्याषोडशी कारणवः न ज्ञातं। नित्याषोडशी कारणवः यद्भवता न ज्ञातं तस्य किं रहस्यम्? ईश्वर उवाच ईश्वरः कथयति शृणुदेवी प्रवक्ष्यामि नित्याषोडशी कारणवं न कदाचित् मया ख्यातं सर्वतन्त्रेषु गोपितम्। इदानीमेव तव यदा त्वया पृष्ठेन मया न ज्ञापितम् इति न कदानीमपि न ज्ञातं। मम हृद्व्योम्न्यवस्थितं कदाचित् मया नैव आख्यातं सर्वतन्त्रेषु गोपितम् अतएव बहु तंत्रेषु गोपितं वर्तते। कालभेद कल्पनया भूतत्वेन व्यवहारः वेद्यत्वेन च प्रत्यक्षत्वाभावात् पारोक्षेण अशेष विभूत्याश्रयत्वात् ईश्वरः। पंचमे श्लोकैः नित्यानां नामधेयानि कथयति शृणुदेवी। शृणुदेवी इत्यादि आरभ्य तत्र पंचश्लोकेभ्यः नित्यानां नामधेयानि कथयति। शृणु स्फुटम् अवधारय प्रवक्ष्यामि प्रकर्षेण वाक्यप्रबन्ध तत्रादौ पर्यन्तां विमर्शपदवीं नेष्यामि नित्या षोडशी कारणवम् इति। तत्र नित्यानां षोडशिकानां नित्यानाम् अर्णवः समुद्रः। तत्रादौ प्रथमा नित्या महात्रिपुरसुन्दरी पठ्यतां भवि तदकामेश्वरी नित्या च भगमालिनी नित्यकलिन्ना विदा नित्या भैरुण्डावन्निवासिनी महाविद्येश्वरी दूती त्वरिता कुलसुंदरी नित्या नीलपताका विजया सर्वमंगला ज्वाला मालिनी चित्रा चेत्येवं नित्यास्तु षोडश। एवं नित्यास्तु षोडश इति अस्य अयम् अर्थः। तो नित्या षोडशक नामोपन्यासः कृतः। अस्य ग्रन्थस्य नित्या षोडशार्णवः इति नाम कथं भवति? यतोहि नित्याः षोडश सन्ति। प्रथमा नित्या कामेश्वरी
और पंचदश तिथिना नित्याः महात्रिपुर सुंदरी नित्या व्यापिका अर्थात पंचदश नित्यासु चंद्रकलासु महात्रिपुर सुंदरी नाम षोडशी नित्या व्याप्नोति तस्याय मुख्यत्वात् अन्यासामपि यद्वा तया अधिष्ठितत्वात् सर्वासां नित्या षोडशकत्वं नित्यात्वम् उक्ता नित्यास्तुतिविरिक्त युक्ते नित्याभि सदशतरा न सन्ति लोके लक्ष्मीदा जगनञ्जरा शमन्त्रा तस्मात् ताः शुभमतयो भजन्तु नित्यं जपार्चा समुपासना विशेषैः प्रपंच सारे अग्रे प्रपंच सारा अस्माभिः अधीयते अग्रे अस्य नित्यानां निरूपणं भविष्यति तो लोके लक्ष्मी धनादि दातृत्वं जगदनुरञ्जना अर्थात् जगद्व्यामोहकत्वं जगद्वश्यं नित्यासदृशाः अन्यत् किमपि नास्ति नित्यासदृशं नित्याभिसदृशतरा तस्मात् ताः तस्मात् शुभमतयः ताः नित्यं जप अर्चा आहुति उपासना इत्यादिभिः नित्यानाम् उपासनां कुर्युः अन्यत्रापि एकमेव प्रकाशाख्यः परः कोऽपि महेश्वरः तस्य शक्तिर्विमर्शाख्या गीयते नित्या या गीयते बुधे विमर्शाख्या च सा नित्या पाञ्चविध्यं समागता तो एक एव शक्तिः तत्र अस्य महद्विस्तरः शैवपरिभाषायां वर्तते एका एव शक्तिः विमर्शाख्या शक्तिः सा विमर्शाख्या शक्तिः भवति स्वातन्त्र्यशक्तिः सा एव स्वातन्त्र्यशक्तिः पञ्चधा स्वात्मानं विभजति तो नित्या पंचधा भेदमापन्ना शृणुदेवी महानित्या माधव त्रिपुर सुंदरी यया विज्ञातया देवी जगत्क्षोभ प्रजायते तो पदानि पंचदश्यन्तं तिथिक्रमेण स्थितः तिथि नायिकानाम् अंगनित्याभ्यर्चत अभ्यर्चत तदनु महानित्या पूर्णाख्या समर्चनीया अर्थात तिथि नायिकानाम् अग्रे वक्षो उपरि यद्भवता प्रोक्तम् कामेश्वरी भगवानिनी नित्यग्लिना भैरुना वनवासिनी इत्यादीनां नायिकानाम् अंगनित्यानाम् अर्चनां विधाय तदनन्तरम् अहः इति षोडश स्वरस्य वाचिका भवति महापूर्णा महानित्या सा महानित्या भवति महात्रिपुरसुन्दरी तस्याः श्रुदेवी महानित्याम् आदौ त्रिपुरसुन्दरी अर्चना काले अंगदेवतानां पूजनं विधाय तदनन्तरं षोडशनित्यानां पूजनं विधाय तदनन्तरं महानित्याया पूजनं क्रियते किन्तु आदौ महानित्याम् आदौ त्रिपुरादौ नाम तत्र किं भवति मूलनिषेचनन्यायेन आदौ महानित्या महात्रिपुरसुन्दर्याः वृत्तान्तं सर्वादौ उपन्यस्यते यया विज्ञातया देवी जगत्क्षोभः प्रजायते अस्या महानित्यायाः विज्ञानमात्रेण ज्ञानेनैव किं भवति जगत्क्षोभः प्रजायते समुदायरूपस्य क्षोभः अर्थात् जगतः षट्पञ्चतत्त्वात्मकस्य जगतः क्षोभः भवति क्षोभः ससुक्षोन्वेक्ष एव आगमयुक्षोभ इति पदेन निर्दिश्यते जगत्क्षोभः प्रजायते जगतः सृष्टिः सर्वादौ ज्ञानेच्छाक्रिया इत्यादि क्रमेण जगतः या सृष्टिर्भवति तादृशी सृष्टिः इदानीमपि भवति अर्थात् हृदये ज्ञानेच्छाक्रियाणाम् ऐकलौल्यं भवति सशिक्षोन्मेष दशायां यादृशक्षोभः भवति क्षोभः भवति हन्त इमे लोकान् लोकपालान् सृजा इति तत्सृष्ट्वा तदेवानुप्राविशत् सोकामयत् स ऐक्षत इति ईक्षणादि कामनादि इत्यादीनां कर्तृत्वम् एतेषाम् एव आगमेषु क्षोभ इति पदेन निर्देशः भवति जगत्क्षोभ तासां विज्ञातमात्रेण अस्य विज्ञानमात्रेण जगत्क्षोभ प्रजायते यया विज्ञातया देवी जगत्क्षोभ प्रजायते महानित्यामेव महात्रिपुरसुन्दरी सर्वादौ व्याख्यायते सा महात्रिपुरसुन्दरी कीदृशी आकाशानिलसप्तार्ची सलिलावनिभेदतः एकैकगुणवृत्त्या च तिथिसङ्ख्यात्वमागता आकाशस्य एकगुणा अनिलस्य द्वौ सप्तार्षि वह्नेः त्रीणि सलिलस्य चत्वारि अवनेः
पंच गुणवती मही एवं पंचचतुः त्रि द्वि एक इति आहत्य तिथि संख्यात्वम् आगता तत्र तिथि संख्यात्वम् अत्र विपरीतेन भवति सलिलः पंचगुण सलिलस्य पृथ्वी प्रथमा तिथिम् आरभ्य पंचमी तिथि पर्यन्तं पृथ्वी तत्त्वं भवति पृथ्वी तत्त्वस्य पंचगुणाः सन्ति और पंचमी षष्ठीम् आरभ्य दशमी एकादशी पर्यन्तम् अपाम् अप्सु चतुर्गुणमयः आपः तद्वत् एते एकैकस्य तिथेः एकैकस्य तिथिसङ्ख्यात्वम् आगताः विमर्शरूपिणी नित्या षोडशी सा विमर्शरूपिणी भगवती सर्वान् तत्त्वान् व्याप्नोति तत्त्वानां गुणान् व्याप्नोति गता सा षोडशभेदे त्रिपुरा परमेश्वरी षोडशभेदैः सा त्रिपुरा परमेश्वरी षोडशभेदमापन्ना सुंदरी आदि महापूर्वं महा आदौ महा तदनन्तरं सुंदरी और त्रिपुरा इति सुंदरी आदि महापूर्वं विचित्रान्तं समन्तता तत्र महापूर्व प्रथमा महात्रिपुर सुंदरी और सर्वान्ते विचित्रा यद्वा चित्रा तत्र नामैकदेशग्रहणे नामदेश भीमसेन इति भीम एव भवति एवं विचित्रा इति येषां मते विचित्रा भवति तस्तेषां मते अपि चित्रा एव तत्र पूजनादि अवसरे चित्रा एव स्वीक्रियते प्रतिपदप्रहृदादेव्यः पौर्णमास्यान्तिका क्रमा एकैकां पूजयेद्यो हि स सौभाग्यं परं लभेत् प्रतिदिनम् एकैकायाः नित्यायाः यदि पूजनं कुर्यात् चेत् तस्य महत् सौभाग्यं जायते तो एकैकस्य तिथेः एकैका नित्या भवति तासां पूजनेन साधकस्य महत् सौभाग्यं भवति अतएव इतः अग्रे श्वः अध्येष्यामः ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्थावभास नारायण आचार्य चरण कमलेभ्यो नमो नमः También tenemos en red, namaste. नारायण